कृष्णस्तुति। श्रियाश्लिष्टो विष्णुः स्थिरचरगुरुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताब्जनयनः गदीशङ्गीचक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं योऽवति निजसुखांशेन मधुहा लये सर्वं स्वामिन् हरति कलया यस्तु स विभुः शरण्यो लोकेशो मम भवतु कृष्णोच्चिविषयः असूनायां यादौ यमनियममुख्यैः सुकरणैर्निरुध्येदं चित्तं यदि विमलमानीय सकलं यामीड्यं पश्यन्ति प्रवरमतयो मायिनमसौ शरण्यो लोकेशो मम भवतु कृष्णोच्चिविषयः पृथिव्यां तिष्ठन् यो यमयति महीं वेदनधरा यमित्यादौ वेदो वदति जगतामीशममलं नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेशो मम भवतु कृष्णोच्चिविषयः महेन्द्राद्रिदेवो जयति दितिजान् यस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते बलारातेर्गर्वं परिहरति योऽसौ विजयिनः शरण्यो लोकेशो मम भवतु कृष्णोच्चिविषयः विना यस्य ध्यानं व्रजति पशुतां सूकरमुखा विना यस्य ज्ञानं जनिमृतिभयं याति जनता विना यस्य स्मृत्या कृमिशतजनिं याति स विभुः शरण्यो लोकेशो मम भवतु कृष्णोच्चिविषयः नरातङ्गोटक्कः शरणशरणो भ्रान्तिहरणो धनश्यामो वामो ब्रजशिशुवयस्योऽर्जुनसखः स्वयंभूर्भूतानां जनक उचिताचारसुखदः शरण्यो लोकेशो मम भवतु कृष्णोच्चिविषयः यदा धर्मग्लानिर्भवति जगतां शोभकारिणी तदा लोकस्वामी प्रकटितविभुः सेतुद्रुदजः सतां दाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेशो मम भवतु कृष्णोच्चिविषयः।